ओम अस्मद्गुरुभ्यो नमः। श्री वेंकटेश मंगलाष्टकम्। श्री क्षोण्यो रमणीयुगं सुरमणि पुत्रोऽपि वाणीपतिः पौत्रश्चन्द्रशिरोमणि फणिपति सय्यासुराः सेवकाः तार्क्ष्यो यस्य रथो महश्च भवनं ब्रह्माण्डमाध्यपुमान् श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्। यत्तेजो रविकोटिकोटिकिरणान् धिक्कृत्य जीयते यस्य श्रीवदनाम्बुजस्य सुषमा राकेन्दुकोटिरपि सौन्दर्यं जन्मनो भवानपि बहून् कान्तिश्च कादम्बिनीम् श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्। नानारत्नकिरीटकुण्डलमुखैर्भूषागणैर्भूषितः श्रीमत्कौस्तुभरत्नमभ्यहृदया श्रीवत्ससल्लाङ्क्षणः विद्योद्वर्णसुवर्णवस्त्ररुचिरो यः शङ्खचक्रादिभिः श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्। यत्फाले मृगनाभिचारुतिलको नेत्रेऽब्जपत्रायते कस्तूरी घनसारकेसरमिल श्रीगन्धसारो द्रवैः गन्धैर्लिप्ततनु सुगन्धसुमनो मालाधरो यः प्रभो श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्। एतद्दिव्यपदं ममास्ति भुवि तत् सम्पश्यतेत्यादरात् भक्तेभ्यः स्वकरेण दर्शयति यत् दृष्ट्यातिसौख्यं गतः एतद्भक्तिमतो महानपि भवाम्भोधिर्नदीति स्पृशन् श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्। यस्वामी सरसस्तटे विहरतो श्रीस्वामिनाम्नः सदा सौवर्णालयमन्दिरो विधिमुखैर्बहिर्मुखैः सेवितः यस्शत्रून् हनयन्निजानवति च श्रीभूवराहात्मकः श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्। यो ब्रह्मादिसुरान् मुनीश्च मनुजान् ब्रह्मोत्सवायागतान् दृष्ट्वा हृष्टमना बभूवहुस्तैरर्चितः संस्तुतः तेभ्यो यः प्रददात् वरान् बहुविधान् लक्ष्मीनिवासो विभुः श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्। यो देवो विवर्तते कलियुगे वैकुण्ठलोकस्थितो भक्तानां परिपालनाय सततं कारुण्यवाराम्निधिः श्रीशेषाख्यमहेन्द्रमस्तकमणिर्भक्तैकचिन्तामणिः श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्। शेषाद्रिप्रभुमङ्गलाष्टकमिदं तुष्टेन यस्ते सितुः प्रीत्यर्थं रचितं रमेशचरण द्वन्द्वैकनिष्ठावता वैवाह्यादिषु भक्रियासु पठितं यैः साधु तेषामपि श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्धरिर्मङ्गलम्।